वैट् बोर्ड् स्वीकरोमि नौ वैट् बोर्ड् अत्र भवन्तः द्रष्टुं न शक्नुवन्ति चिन्ता मास्तु सामान्यतया संयुक्ताक्षराणां विषये वयं दृष्टवन्तः अत्र लेफ्ट् रैट् माडल् भवति अनन्तरं एतद् टाप् डौन् माडल् भवति इति सामान्यतया लेफ्ट् रैट् माडल् मध्ये अधिकं कष्टं नास्ति टाप् डौन् माडल् मध्ये कुत्रचित् टाप् डौन् न दृश्यते टाप् डौन् अस्ति किन्तु टाप् डौन् इति न दृश्यते अन्य एकः विषयः यद्यपि एक लेफ्ट् रैट् टाप् डौन् माडल् अस्ति तथापि नूतनतया अपि वयं लिखामः तादृशमपि भवति अतः किञ्चित् अभ्यासः आवश्यकः तद् दृष्ट्वा वयं गच्छामः अस्तु अहम् इदानीं किं करोमि एकं पदं लिखामि दृढम् एतत् संयुक्ताक्षरं नास्ति सामान्य अक्षरमेव किन्तु कुत्रचित् ईदृशं लिखन्ति अन्यत्र अन्यरीत्या अपि लिखन्ति कथं लिखन्ति इत्युक्ते दृढम् इति अपि लिखन्ति अतः अस्माकं द्वयमपि समानमेव किन्तु लेखनसमये ईदृशं द्रष्टुं शक्नुमः अतः वयं किं कुर्मः अन्य कलर् स्वीकृत्य अहं करोमि द्वयमपि शुद्धम् एतदपि दृ इति एव पठनीयम् अत्र द अस्ति अनन्तरम् अधः सि अस्ति किन्तु मर्ज् कृतम् इति कारणात् एतत् टाप् डौन् माडल् एव अतः ईदृशमपि लिखन्ति द्वयमपि शुद्धम् अन्य एकः शृगालः कथं लिखामः शृगालः ईदृशं लेखनीयम् अत्र एतदेव शकारः शिवशकारः अतः ऋ किन्तु ईदृशं न लिखामः अतः अत्र अनुमतिः नास्ति ईदृशरूपमेव स्वीकरोति शृगालः उच्चारणं समानमेव किन्तु लेखनम् ईदृशं लेखनीयं शृगालः राष्ट्रम् राष्ट्रं रा इष् ट ट्र एव सामान्यतया ग्रामः इति लिखामः चेत् इग् लिखित्वा अनन्तरम् एकं स्लाश् कुर्मः अत्र स्लाश् न चलति अतः ईदृशं लेखनीयम् अत्र एतदेव एतत् राष्ट्रम् इट् इर् अ पूर्वम् इष् अनन्तरं रा रा इष् इट् इर् अ अनन्तरम् इम् राष्ट्रम् स्पष्टम् एक भिन्नरीत्या लिखामः तावदेव एतत् पुनः पुनः पुस्तकं पठामः चेत् वयम् अवगच्छामः कष्टमेव न भवति अभ्यासमपि कुर्मः अहम् ईदृशपदानि न दत्तवान् केन कारणेन एकवारं परिचयः भवतु इति कारणात् एव अनन्तरं हृदयं कथं लिखामः हृदयं हृदयम् अत्रापि कृ कथं लिखामः का लिखित्वा अधः सि अत्र वयं यदा हकारः भवति अत्र सि अधः न स्थापयामः उदरे स्थापयामः तावदेव अत्र
अत्र न भवति, अत्र भवति, तावदेव व्यत्यासः। हृदयं, हृदयम्। अनन्तरम् अन्य एकः अस्ति, पुस्तकेषु वयं दृष्टवन्तः स्युः। अत्र एकम् अहं लिखामि। गतेपि। अत्र एतस्य नाम अवग्रह, अवग्रहचिह्नम्। एतस्य उच्चारणं नास्ति, किन्तु यदा सन्धिविच्छेदं कुर्मः तत्र अकारः अस्ति इति सूचनार्थम् ईदृशी एका व्यवस्था। एतस्य उच्चारणं गतेपि, एतस्य नाम अवग्रहः, एतस्य उच्चारणं शून्यम्, उच्चारणं नास्ति। कथं वयं पठामः? गतेपि इति पठामः, तथापि लेखनसमये एक अवग्रहचिह्नं भवति। पुस्तकेषु एतत् वयं द्रष्टुं शक्नुमः। अतः गतेपि अवग्रहचिह्नं यस् इव भवति। अनन्तरम् अन्य एकं ब्रह्म, बहु परिचितः एव। ब्रह्म, एतत् टाप् डौन् माडल् एव, किन्तु हकारात् अधः मकारस्य आरम्भः न भवति, उदरे भवति। एतदेव म अनन्तरं म, ब्रह्मा। स्पष्टम्? हकारः भवति चेत् सामान्यतया अधः न भवति। अत्र संयुक्ताक्षरसमये उदरे आरम्भः भवति। ब्रह्म। जिह्वा, जिह्वा मुखे भवति किल, अकारः लिखित्वा अत्र उदरे वा लिखामः। जिह्वा दीर्घम् इति कारणात् एकः स्तम्भः अपि स्थापयामः। जिह्वा एकं संयुक्ताक्षरं जि इह् इव् आ, जिह्वा। अनन्तरं प्रह्लादः। एतत् सर्वं किञ्चित् वयम् अभ्यासं कुर्मः, अतः एव इदानीं वयं दृष्ट्वा अग्रे गच्छामः। प्रह्लादः, वयं जानीमः प्रह्लादः भक्तः। प्रह्लादः इह् इल् आ दः। पुनः अत्र लकारः कुत्र लिखितमस्ति? उदरे। हकारस्य एतत् टाप् डौन् माडल् एव। ह अस्ति इति कारणात् अतः ला अस्ति, अतः ह प्रति एतत् न गच्छति, स्वरः न गच्छति। अत्र लकारस्य उपरि एव लोयर् माडल् मध्ये अस्ति इति कारणात् स्वरस्य योजनं भवति। अतः प्रह्लादः, प्रह्लादः। अनन्तरं ग्राह्यः, अन्य एकम्। एकवारम् अवगच्छामः चेत् बहु सुलभं, टाप् डौन् माडल् एव, किञ्चित् भिन्नरीत्या लिखन्ति। अनन्तरं ग्राह्यः, यत्र हकारः भवति अत्र तादृशम् ईदृशं भवति। अत्र किं करणीयं? पुनः टाप् डौन् एव, यकारः अधः न भवति, मध्ये भवति। अनन्तरम् एतत् मन्दिरेषु एकः भवति किल दीपः, तादृशं करणीयम्। ईदृशं यकारः न लिखामः, ईदृशं लिखामः। एतत् अत्र संयुक्ताक्षरे ईदृशं कुर्मः चेत् अत्र कः अर्थः? कः अर्थः इत्युक्ते हकारः पूर्णतया अस्ति,
तथापि परे यकारः ईदृशं लिखितम् इति कारणात् अत्र हकारः प्योर् व्यञ्जनं भवति. हकारः प्योर् व्यञ्जनं भवति. अत्र इह् एव भवति. ग्राह्यः. इदानीम् अहम् इदानीम् ईदृशं लिखामि चेत् पश्यतु. हकार कृत्वा ईदृशं लिखामि ग्राहयः भवति. ग्राह्यः न भवति. ग्राहयः भवति. अनन्तरम् अतः स्लाश् कुर्मः चेत् ग्राह्यः भवति. किन्तु एतस्य अनुमतिः नास्ति. अतः पूर्णतया हकारं लिखित्वा यकारः ईदृशम् एकः दीपः इव वयं कुर्मः चेत् ग्राह्ये इति वयं पठामः. एकदिने अवगमनं न भवति चिन्ता मास्तु. पुनः पुनः पठामः चेत् पुस्तकं पश्यामः चेत् सुलभं भवति एव. बहु विषयः किमपि विषयः नास्ति. अनन्तरम् अन्य एकः ज्ञेयः ज्ञानं ज्ञेयः उच्चारणं बहु सुलभम्. अस्माकं तु कष्टं नास्ति. ज्ञानम् अत्र किं भवति इज् इङ् ए ज्ञे इज् इङ् ए ज्ञे तावदेव. अनन्तरं यः ज्ञेयः. इज् इङ् अत्र लेफ्ट् रैट् माडल् वा टाप् डौन् माडल् वा किमपि कार्यं न करोति. ईदृशमेव लेखनीयं. पूर्णतया एक नूतन अक्षरस्य प्रयोगः अस्ति. एकवारं वयं पश्यामः चेत् अवगच्छन्तु. अत्र ज्ञेयः इति लिखितमस्ति. एतत् किं सूचयति? अत्र एकं चित्रम्. एकैक अक्षरम् एकं चित्रं. तत् चित्रं किं सूचयति? तत् चित्रम् एकशब्दस्य उच्चारणं सूचयति. अत्र इदानीम् अहम् ईदृशं लिखामि. एतत् किं सूचयति? आ इति सूचयति. अहम् ईदृशं लिखामि चेत् पुनः एकं चित्रं. भवन्तः कथं पठन्ति? अहम् इति पठन्ति. अत्र एतत् चित्रं किं शब्दं सूचयति? ध्वनिं सूचयति. अहम् इति सूचयति. अतः एकैक अक्षरं वा अथवा एकैकपदे यत् टेक्स्ट् भवति तद् सर्वं किम् इत्युक्ते एक मैपिङ्ग् ध्वनि तस्य मैपिङ्ग् भवति. तावदेव, अन्य किमपि नास्ति. अतः एकचित्रम् इति चिन्तयतु. इदानीम् अत्र एकं चित्रं लिखितमस्ति. एतस्य चित्रस्य ध्वनिरूपं किं? ध्वनिरूपं ज्ञेयः. ध्वनिरूपं ज्ञेयः तावदेव. अत्र एतद् ध्वनिमुद्रणं भवति चेत् अक्षरस्य आवश्यकता एव नास्ति. कुत्रचित् पुस्तके वयं पठितुम् अवगमनं भवति इति यत्र भवति तत्र ईदृशपदानां चित्रपदानाम् आवश्यकता अस्ति. अस्माकं स्तरे वयं कथम् अवगच्छामः? एकैक अक्षरम् एक ध्वनेः चित्रम्. अक्षरम् एकं चित्रं तद् किं सूचयति? तस्य ध्वनिरूपं सूचयति. ईदृशध्वनिः अस्ति. आ इति लिखामः चेत् आ शब्दस्य चित्रम्. एतद् ई चित्रस्य चित्रम्. ई शब्दस्य ऊ शब्दस्य चित्रं तावदेव. अनन्तरं विद्धि. विद्धि कथं लिखामः? मां विद्धि जानातु इति अर्थे भवति. विद्धि. टाप् डौन् माडल् एव. दकारः अधः चतुर्थ द. यदा ईदृश एकं वाल् पुच्छं भवति, पुच्छस्य पार्श्वे दकारं लिखामः. विद्धि. अस्तु. अनन्तरम् उत्तराणि. उत्तराणि. इत् ता. अत्र किम् अस्ति? उ इत्
इत् अनन्तरं राणि उत्तराणि यदा इत् इत् भवति तदा ईदृशं लेखनीयम् एकः स्तम्भः सामान्यतया ता लिखतु ता उपरि एका लघु रेखा भवति तावदेव इत्थ कथं लिखामः प्रथमं ता लिखतु ता उपरि एका रेखां स्थापयतु इत्थ उत्तराणि उत्तरा ईदृश अभ्यासम् अहं न दत्तवान् केवलं एकवारं पाठयित्वा अनन्तरं ददामि इति एव अद्य एतत् सर्वं भवति इतः परम् ईदृशपदानाम् अभ्यासः भवति अनन्तरं भक्तिः भक्तिः भक्तः भक्तिः कथं लिखामः भक्तिः ईदृशं लेखनीयम् एकं नूतनचित्रम् इक्तिः इक् इत् इहि एतदेव अनन्तरम् आरम्भे बा अस्ति बा इक् इत् इहि भक्तिः किन्तु ईदृशं न लिखामः अत्र एकं नूतनचित्रं भवति नूतनचित्रं कथं भवति ईदृशं लिखामः टी लिखतु अनन्तरम् एकः स्तम्भः अनन्तरम् अत्र एकं पुच्छम् अनन्तरम् अत्र एकं पुच्छम् इक्त एतदेव इक्त अनन्तरं भक्ति अत्र करोति भक्ति अत्र करोति भक्तिः एतद् इक्त इक्त ईदृशरूपं स्वीकरोति भक्तिः रक्तं रक्तः रक्तं कथं लिखामः र इक्त इं रक्तं रक्तं अनन्तरम् अन्ये कानिचन पदानि वयं पश्यामः दुःखं सामान्यपरिचितपदानि एव दुःखं कथं लिखामः दु दुःखं दुःखं दु अत्र विसर्गः अनन्तरं ख द्वितीयः ख दुःखं दुःखितः दुःखम् अनन्तरं मुख्यः मुख्यः कथं लिखामः मुख्यः मुख्यः ख स्तम्भं निष्कासयामः तावदेव ख मध्ये एकः स्तम्भः अस्ति किल ख मध्ये एकः स्तम्भः अस्ति स्तम्भं निष्कासयामः चेत् ईदृशरूपं मिलति तावदेव एतद् लेफ्ट् रैट् माडल् तत्र स्तम्भनिष्कासनं भवति तावदेव मुख्यः अन्ये उच्छ्वासः निश्वासः उच्छ्वासः उच्छ्वासः कथं लिखामः उ इच् उच्छ्वासः उ इच् द्वितीय च अधः यद् टाप् डौन् माडल् एव अधः वकारः अस्ति इति कारणात् उपरि स्वरः न भवति केवलं इच् इति एकं व्यञ्जनमेव प्योर् व्यञ्जनम् उच्छ्वासः उच्छ्वासः विश्वामित्रः विश्वामित्रः एदेव विश्वामित्रः अत्र किम् अस्ति पश्यामः चेत् वि अस्ति अनन्तरं शिवशा इष्
अनन्तरं वा मित्रः विश्वामित्रः किन्तु ईदृशं लेखितुम् अनुमतिः नास्ति एतद् इष् ईदृशरूपं स्वीकरोति अत्र उपरि दत्तरूपं स्वीकरोति विश्वामित्रः एतद् लेफ्ट् रैट् माडल् मध्ये अहं लिखितवान् अस्मि टाप् डौन् माडल् मध्ये अपि लेखितुं शक्नुमः टाप् डौन् माडल् भवति चेत् किं भवति विश्वामित्रः एकस्तम्भ अत्र उपरि इष् अनन्तरं वा अतः टाप् डौन् माडल् अतः वा अस्ति इति कारणम् उपरि इष् प्योर् व्यञ्जनं भवति शकारः न भवति विश्वामित्रः शकारः इष् इष् कुत्रचित् एतत् स्तम्भं निष्कास्य ईदृशं भवति कुत्रचित् ईदृशरूपं स्वीकरोति रूपद्वयम् अस्ति अतः वयं पश्यामः ईदृशमेव भवति अवश्यम् इति भवति चेत् अवश्यं कथं लिखामः अवश्यम् आगच्छतु अवश्यं शकारस्य अन्तिमस्तम्भः निष्कासितम् अतः अवश्यम् अन्यरीत्या अपि लेखितुं शक्नुमः अवश्यम् ईदृशमपि लेखितुं शक्नुमः ईदृशमपि लेखितुं एतस्य उच्चारणमपि इष् एव शिव इष् एतस्य उच्चारणमपि इष् एव संस्कृतिः संस्कृतं संस्कृतिः उपरि अनुस्वारः भवति संस्कृतिः अत्र संस्कृतिः एतत् अनुस्वारः एक बिन्दु संस्कृतिः चेतांसि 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 कथं लिखामः चे ता अनन्तरम् अत्र बिन्दु चेतांसि एक उपरि बिन्दु भवति उच्चारणं चेतांसि अनन्तरम् अन्येकं पश्यामः एतत् सर्वं अस्माकं पुस्तकेषु ईदृशरूपं वयं पश्यामः अतः ज्ञानम् आवश्यकं विद्यालयः परिचितमेव अतः अहम् एकवारं लिखामि विद्यालयः एतत् टाप् डौन् माडल् एव दकारः अस्ति दकारस्य अधः यकारः अस्ति किन्तु तादृशं वयं न लिखामः द अनन्तरं य ईदृशं न लिखामः एक परिष्कृतरीत्या ईदृशमेव लिखामः विद्यालयः विद्या विद्यालयः ईदृशरूपं भवति अनन्तरं भद्रं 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 बा दकारः रेपः सामान्यतया ग्रामः मध्ये किं कुर्मः गा लिखित्वा एक स्लाश् कुर्मः तादृश स्लाश् अत्र दकारस्य एक पुच्छमस्ति किल तत्र स्लाश् कुर्मः भद्रं भद्राणि भद्रम् इति भवति एतत् टाप् डौन् माडल् एव उपरि द अस्ति अधः रेपः अस्ति उपरि द अस्ति इति कारणात् तत्र प्योर् दकारः भवति इत्येव भवति अतः भद्रम् यदा समाप्तः भवति पुनः 5 निमिषानन्तरं वयं पुनः अत्र योजयामः पार्श्वे भद्रं परश्वः परश्वः लिखामः
परश्वः इष् शिव इष्येव किन्तु ईदृशरूपं स्वीकरोति परश्वः श्वः एतत् सर्वम् ईदृशं वयं लिखामः परश्वः पार्श्वे पार्श्वे भवति मम गृहस्य पार्श्वे मन्दिरम् अस्ति अय्यप्पमन्दिरम् अस्ति पार्श्वे पा पा उपरि सि अस्ति रेपः भवति प्रथमं तस्य उच्चारणं भवति पार् इष् व ए पार्श्वे शकारः शिवशकारः एव ईदृशम् एतत् टाप् डौन् माडल् एव शकारः अधः वकारः अस्ति इति कारणेन इष्व अनन्तरं रेपः अस्ति इति कारणेन पूर्वं रेपः अतः पार्श्वे पा ऋ इष् इव् ए न ए एव पार्श्वे पा इर् इष् व ए वा ए वे पार्श्वे ईदृशं लेखितुम् अनुमतिः नास्ति इति कारणात् वयं उपरि यथा लिखितं तथा वयं लिखामः अवश्यम् अवश्यम् इदानीं वयं जानन्ति भवन्तः जानन्ति एव अहं पूर्वं लिखितवान् स्यात् बहु सुलभम् अ व अवश्यम् अत्र ईदृशमपि लेखितुं शक्नुमः अनन्तरं ईदृशमपि लेखितुं शक्नुमः अवश्यम् अवश्यम् किन्तु यदा श्रीमती भवति इदानीं श्रीमती अत्रापि किम् अस्ति अत्र इष् इर् ई मति इष् इर् किन्तु इष् इर् वयम् ईदृशं लेखितुम् अनुमतिः नास्ति ईदृशं लेखितुम् अनुमतिः नास्ति अतः ईदृशमेव लेखनीयं श्रीमती श्री सर्वम् एकरूपमेव अन्य द्वितीयरूपमेव नास्ति तत्र अनुमतिः नास्ति श्रीमतिः अनन्तरं श्रीमान् श्रीः सर्वम् ईदृशं लेखनीयं श्रीः श्री अनन्तरं श्रावणमासः श्रावण एकवारं लिखामि सर्वं टाप् डौन् माडल् एव श्रावणः श्रावणः मासः श्रावण इष् इर् श्रावणः नाट्यं नाट्यं कथं लिखामः नाट्यं ईदृशं लेखितुं शक्नुमः किन्तु अनुमतिः नास्ति मध्ये इट् एतत् स्लाश् अनुमतिः नास्ति अतः वयं किं कुर्मः अन्यरीत्या लिखामः ना टा लिखतु अनन्तरं टकारस्य उदरे यकारः एकदीपवत् मन्दिरेषु ईदृशं कुर्वन्ति किल तादृशम् एतदपि टाप् डौन् माडल् एव अतः टा उपरि अस्ति इति कारणात् अत्र स्वरः न गच्छति नाट्यम् ईदृश सिम्बल् भवति चेत् नाट्यम् इति पठामः यद्यपि पूर्णतया टकारः अत्र लिखितमस्ति तथापि एतद् इट् एव केन कारणेन परे विद्यमान यकारस्य रूपं पूर्वविद्यमानटकारः प्योर् व्यञ्जनम् इति सूचयति नाट्यम् एतत् नाटयं भवति एतत् नाटयं भवति अस्तु अनन्तरम् अद्भुतं कानिचन पदानि अद्य अहं लिखामि इतः परम् अस्माकम् एतत् लेखने किमपि कष्टं न भवति
अद्भुतम् अत्र त्री टैर् माडल् भवति इति चिन्तयामि न 2 टैर् एव दकारः भवति किल अत्र एव बकारः लिखामः अद्भुतम् अद्भुतम् ये 2 टैर् माडल् एव उपरि दा पुच्छमध्ये एव बकारः लिखित्वा अधः उ अद्भुतम् उपरि स्वरः न गच्छति दकारः एव अद्भुतं यद्यपि दकारः पूर्णतया लिखितं तथापि तत्र स्वरः न गच्छति केन कारणेन 2 टैर् माडल् अद्भुतम् अनन्तरं द्राक्षा द्राक्षा कथं लिखामः द स्लैश द्राक्षा द्राक्षाफलानि द्राक्षाफलं द्राक्षा वृक्षः क्ष द्राक्षा उत्तिष्ठतु उत्तिष्ठतु उ इत्ति कथं लिखामः एक रेखा अनन्तरं ता उत्ति इष्टतु उत्तिष्ठतु उत्तिष्ठतु उत्त ईदृशं लेखनीयम् उत्तिष्ठतु अनन्तरं दौर्बल्यं दौर्बल्यं दुर्बलत्वं लकारस्य उपरि लघु एतत् स्तम्भः तद् निष्कासितं दौर्बल्यम् ईदृशम् एतत् स्तम्भं स्थापयामः दौर्बलयं भवति दौर्बलयं वयं न इच्छामः अतः दौर्बल्यं बल्लूकः एक लकारः 2 टैर् माडल् एव बल्लूकः बल्लूकः कश्चित् कथं लिखामः कश्चित् बालकः तत्र तिष्ठति कश्चित् कश्चित् अत्रापि एतत् शिवशा एव अनन्तरं चकारः क शिवशा इष्यु भवति उपरि अस्ति इति 2 टैर् माडल् एव उपरि ईदृशं शकारं लिखामः वयं जानीमः पूर्वमेव वयम् उक्तवन्तः इष्यु अनन्तरं चकारः प्रथमचकारः कश्चित् कश्चित् विद्वान् विद्वान् बहु परिचितपदं विद्वान् कथं लिखामः विद्वान् दकारस्य पुच्छमध्ये वकारं लिखामः तावदेव विद्वान् रक्तम् अश्वः अश्वः कथं लिखामः अश्वः पद्मं पद्मावती पद्मं